चिंत्या व्यक्त रूपाय निर्गुणाय गुणात्मने समस्त जगताधार मूर्तये ब्रह्मणे नमो नमः। श्री सोमनाथ संस्कृत विश्वविद्यालयेन समायोजिते शास्त्र परिचय प्रकल्पे ज्योतिषशास्त्र परिचय प्रसंगे भवतां स्वागतं करोम्यहं नित्यानंद ओझा सहायकाचार्यः ज्योतिषम्। मम विषयः वर्तते हस्तरेखा रमलशास्त्रस्वरूपं च। एका उक्तिः वर्तते ग्रहाधीनं जगत् सर्वं, समस्त विश्वं ग्रहाधीनम् एव अस्ति। वस्तुतः भूमौपरि सर्वे चराचराः ग्रहाधीना एव भवन्ति। आकाशस्थानां ग्रहनक्षत्रादिपिण्डानां प्रभावस्य वर्णनं यस्मिन् शास्त्रे भवति तत् ज्योतिषशास्त्रम् इति कथ्यते। वस्तुतः ज्योतिषशास्त्रस्य मुख्यत्वेन त्रयो विभागाः वर्तन्ते: सिद्धांत संहिता, होरा। तथापि उपांगेन ज्योतिषशास्त्रस्य अनेके विभागाः वर्तन्ते। तेषु विभागेषु इमौ हस्तरेखा रमलशास्त्रस्वरूपं च। रमलशास्त्रस्वरूपम् अन्यतमो विभागो स्तः वर्तते। समुद्रमुनिना इदं शास्त्रम्, एतस्य शास्त्रस्य रचना कृता वर्तते। हस्तरेखाणां दर्शनेन, तस्मिन् शास्त्रे हस्तरेखाणां दर्शनेन मनुष्यस्य शरीरस्य लक्षणेन हस्ते शरीरस्य चिह्नेन मानव जीवने शुभाशुभस्य विचारः क्रियते आचार्येण। वस्तुतः नराणां हस्तरेखाणां निर्माणं ब्रह्मणा क्रियते। मानव जीवनं पर्यन्तम् आसां रेखाणां स्थितिः मानव हस्ते भवति। वस्तुतः यथा जातकशास्त्रे जन्मकुण्डली सहायेन मानव जीवनस्य प्रत्येकस्य पक्षस्य विवेचनं भवति, तथैव सामुद्रिकशास्त्रेपि हस्तरेखा सहायेन प्रत्येकस्य विषयस्य चर्चा कृता वर्तते आचार्यैः। इदानीं एका उक्तिः मया स्मर्यते: एवं चराचरं ज्ञेयं रेखाभिः सम्प्रकाश्यते, भूतं भविष्यं वर्तमानं दीपिकाभिर्दीप्यते। अर्थात यथा दीपः अंधकारे वस्तूनि सम्प्रकाशयति, तथैव इमाः रेखाः मानव जीवने भूतं भविष्यं वर्तमानं कालानाम् उद्घाटनं कुर्वन्ति। इदानीं हस्तरेखावलोकने केषाञ्चन विषयाणां ध्यानं दातव्यं भवति। हस्तरेखा विमर्श क्रमे द्रव्य दक्षिणादिर्युक्तस्य पुरुषस्य दक्षिणहस्तस्य आधारेण कन्याया वामहस्तस्य आधारेण च विचारः करणीयः। एवमपि शास्त्रे द्रष्टुं शक्यते, कन्योचित
कन्यास्वरूपोचित पुरुषस्य वामहस्तस्य विचारः क्रियते, पुरुषगुणोचित कन्याया दक्षिणहस्तस्य विचारः क्रियते। 14 वर्षेभ्यः न्यूनवयसः बालकस्यापि वामहस्त एव अवलोकनीयः। हस्तावलोकने रात्रिकाले, संध्याकालो, प्रहसनकाले, मार्गे च निषिद्धमस्ति। दैवज्ञः सदैव श्रद्धायुक्तस्य पुरुषस्य कुलं, जातिं, देशम्, आकारादिकं ज्ञात्वा एव तस्य स्वच्छस्य शुद्धस्य च हस्तस्य अवलोकनं स्पर्शं च कृत्वा हस्ते ग्रहनक्षत्रादिकानां स्थित्यादिकं दृष्ट्वा एव शुभाशुभस्य आदेशं कुर्यात्। यदि रात्रिकालेपि हस्तावलोकनम् आवश्यकं स्यात् तर्हि दीपस्य पंचोपचारैः पूजनं कृत्वा एव विचारं कुर्यात् इति हस्तसञ्जीवनीकारेण उक्तं वर्तते। रात्रौ दीपं पुरस्कृत्य सम्पूज्यैनं यथाविधि स्त्रियो वामकरः वामे स्वहस्ते न्यस्य वीक्षयेत्। हस्तरेखाणां विचारक्रमे हस्तस्य परिभाषाया ज्ञानम् आवश्यकम् अस्ति। यतो हि अन्येषु कार्येषु हस्तस्य परिमाणं कर्पूरतः अङ्गुल्यान्तपर्यन्तं मन्यते, परं च अत्र हस्तस्य परिमाणं भिन्नमेव स्वीक्रियते। सामुद्रिकशास्त्रे मणिबन्धात् अङ्गुल्यान्तपर्यन्तं यः भागः अस्ति सः हस्त इति कथ्यते। इतः परं मणिबन्धः कः भवति? तदा हस्तमूलं मणिबन्धः इति कथ्यते। अर्थात् यस्मात् स्थानात् करतलस्यारम्भः भवति तत् स्थानमेव मणिबन्धः इति कथ्यते। हिंदी भाषायां मणिबन्धं कलाई इति शब्देन अभिधीयते। मणिबन्धः यदा स्वच्छः, ध्वनिरहितः, मांसलयुक्तः स्यात् तदा मनुष्यः राजा भवेत्। यदा च कृशः, शब्दसहितश्च स्यात् तदा मनुष्यः दरिद्रः भवेत् इति ज्ञेयम्। इतः परम् अंगुलीनां विचारः क्रियते। यत् दक्षिणहस्ते वामभागतः क्रमेण कनिष्ठा, अनामिका, मध्यमा, तर्जनी, अंगुष्ठश्च। कनिष्ठ्या अंगुल्याः अपरं नाममपि आचार्यैः वर्णितमस्ति। कनीनिका, लघुस्तारा, काञ्चनी। कनिष्ठा यदा अनामिकाया तृतीय पर्वतं पर्यन्तम् एव स्यात्। तृतीय पर्वात् ऊर्ध्वभागपर्यन्तं यदा न गच्छेत् तदा मनुष्यः सामान्यमेव धनयुक्तः भवेत्। यदा तृतीय पर्वतः ऊर्ध्वं भागपर्यन्तं गच्छति तदा धनधान्ययुक्तं च भवेत्। अनामिका अंगुल्यापि सावित्री, गौरी, भगवती, शिवा एतानि नामानि सन्ति। मध्यमा अंगुल्याः ज्येष्ठा, मध्या, लक्ष्मी, सौभाग्यवती एतानि नामानि सन्ति। मध्यमा अंगुलिः यदा अत्यधिका दीर्घा स्यात् तदा शुभकरी
न भवति। तर्जनी तर्जनी अंगुल्या अपि प्रदेशनी शत्रुघा आद्या गवेषणी एतानि नामानि सन्ति। इतः परः अंगुष्ठस्य विचारः क्रियते। अंगुष्ठस्य अपरं नाम हंसः आचार्येण उक्तः वर्तते। अंगुलीनां लक्षणम् इतः परम् आवश्यकं भवति। अंगुल्यः यदा दीर्घा सूक्ष्मा मांसयुक्ताः सरलाः सुकोमलाश्च स्युस्तदा श्रेष्कर्यः भवन्ति। यदा ताः वक्राः शुष्काः स्थूलाः विरलाश्च स्युस्तदा मनुष्यः दुःखी भविष्यति इति ज्ञातव्यम्। उक्तं च यच्छन्ति विरलाः शुष्काः स्थूला वक्रा दरिद्रतां शस्त्रघातो बहिर्नाम्ना श्रेष्ठत्वं जीवितास्थिताः। इतः परं हस्तरेखाणां शुभाशुभलक्षणस्य विचारः अस्माभिः करिष्यते। हस्ते यदा सूक्ष्माः स्निग्धाः गम्भीराः प्रलम्बाः मधुपिङ्गलवर्णाः अव्यावृताः ततश्छेदाः च रेखाः स्युः तदा सदैव ऐश्वर्यं प्रददति। एतद् भिन्नाः रेखाः अशुभानि फलानि प्रयच्छन्ति। अर्थात् छिन्नाः सपल्लवाः रुक्षाः विवर्णाः स्थूला च रेखाः क्लेशं ददति। उक्तं च क्लेशं सपल्लवा रेखा छिन्ना जीवित संशयं कदन्नं परुषा द्रव्य विनाशं विषमार्थे। किंच यदा हस्ते अल्परेखाः बहुरेखा वा स्युः तदपि मनुष्यः अल्पायुः धनहीनश्च भवेत्। उक्तं च अरेखं बहुरेखं वा येषां पाणि तलं नृणां ते स्युः तल्पायुषो निस्वा दुःखिता न प्रसन्ति। इतः परं हस्ते पर्वतानां विचारः क्रियते। यतोहि हस्ते पर्वतानां ज्ञानवशात् एव मुख्यत्वेन शुभाशुभस्य ज्ञानं कर्तुं शक्यते। हस्तस्य करतले अङ्गुलीनाम् अधोभागेषु सूर्यादिग्रहाणां पर्वतानां कल्पना आचार्यैः कृता वर्तते। अङ्गुलीनाम् अधोभागेषु यानि उन्नतस्थानानि दृश्यन्ते तानि पर्वताः इति कथ्यन्ते। पर्वतस्य विचारक्रमेण कनिष्ठाया अधोभागे बुद्धपर्वतः भवति। अंगुष्ठस्य मूलभागे शुक्रपर्वतः भवति। अनामिकायाः अधोभागे सूर्यपर्वतः भवति। मध्यमायाः अधोभागे शनिपर्वतः भवति। तर्जनी अंगुल्याः अधोभागे गुरुपर्वतः भवति। बुधपर्वतात् अधः मंगलपर्वतः भवति। मंगलपर्वतात् अधः चन्द्रस्य पर्वतः भवति। यस्य ग्रहस्य पर्वतः शुभलक्षणयुक्तः भवति तस्य ग्रहस्य संबंधित सर्वेषां विषयाणां वस्तूनां च लाभः भविष्यति इति ज्ञातव्यम्। अनन्तरं हस्ते प्रमुखाणां रेखाणां विचारः करिष्यति।
जीवन रेखा अथवा पृथ्वी रेखा। इयं रेखा तर्जनी अंगुष्ठयोः मध्यभागतः प्रारभ्य मणिबन्धाभिमुखं गच्छति। इयं रेखा यदा छिन्ना वेदयुक्ता च न स्यात्, दीर्घा स्पष्टा नातिसूक्ष्मा न वक्रा स्यात्, तदा मनुष्यः आयुष्यमान् सच्चरित्रस्वभावयुक्तः भवति। मनुष्यः पितृसुखं प्राप्नोति। यदा इयं रेखा छिन्ना भिन्ना भग्ना च स्यात्, तदा मनुष्यः मन्दप्रज्ञः दुर्बलः स्वल्पायु च भवति। यया रेखया आयुषः अपि विचारः भवति। उक्तं च म्लाना छिन्ना भिन्ना रूपा यदा सा, मन्दप्रज्ञो दुर्बलोऽसौ विवादी, गर्वैर्युक्तो दुर्भगो दुःखजीवी, यस्मिन् माने जायते सा च करुणा। इत्यादिना यावत् प्रमाणक वर्षेषु इयं रेखा छिन्ना भेद युक्ता च स्यात्, तावत् प्रमाणक वर्षेषु कष्टम् आयाति। इतः परं हृदय रेखा अथवा आयु रेखाया विचारः करिष्यते। इयं रेखा कनिष्ठायाः अधोभागतः गुरुपर्वताभिमुखं याति। यस्याः रेखायाः दैर्घ्यस्य आधारेण मनुष्यस्य आयुषः निर्धारणं क्रियते। यदि आयुष्य रेखा प्रारम्भतः कनिष्ठायाः अधोभागे अर्थात् बुधपर्वतान्तं यावत् गच्छेत्, तर्हि मनुष्यस्य आयुष्यमानं 25 वर्षाणि भवतुमर्हति। यदा च इयं रेखा अनामिका अंगुल्याः अधोभागपर्यन्तम् एव गच्छति, तदा 50 वर्षाणि मनुष्यस्य आयुमानं ज्ञातव्यम्। इतः परं यदा मध्यमा अंगुल्याः अधोभागतः यदा भागपर्यन्तं यदा इयं रेखा गच्छति, तदा 75 वर्षाणि पर्यन्तं मनुष्यस्य आयुष्मानं ज्ञेयम्। यदा च गुरुपर्वतं यावत् इयं रेखा गच्छति, तदा मनुष्यः दीर्घायु भवति। आयुष्य रेखा यदि स्निग्धा वेदरहिता च स्यात्, तर्हि जीवने आरोग्यं लभते। एतादृशी रेखाभिः युक्तः जनः शान्तचित्तः दीर्घायु च भवति। एतद् विपर्ये सति जीवनं रोगयुक्तं भवति। यावत् प्रमाणक वर्षेषु आयुरेखा छिन्ना वेदयुक्ता भवति, तावत् प्रमाणक वर्षेषु मनुष्यं शारीरिक कष्टं भवति। वस्तुतः आयुषा विचारक्रमे 32 वर्षपर्यन्तम् अल्पायुः, 70 वर्षाणि पर्यन्तं मध्यमायुः, 100 पर्यन्तं दीर्घायुः इति मन्यते। यस्य हस्ते हृदयरेखा न स्यात्, तर्हि सः निसर्गात् कुवृत्तः भवति। यदा च स्पष्टा न स्यात्, तदा हृदयघातेन तस्य मृत्युः भवेत् इति ज्ञातव्यम्। यदा इयं रेखा पिङ्गलवर्णा स्यात्, तदा यकृतरोगः भवति इति ज्ञातव्यम्। यदा इयं रेखा अनामिका या अधोभागतः प्रारभ्य गच्छेत्, तदा
अत्यधिक श्रमेण द्रव्यस्य प्राप्तिः भवति इति ज्ञातव्यम्। इतः परं मस्तिष्करेखा अथवा मातृरेखायाः विचारः करिष्ये। इयं रेखा प्रायशः जीवनरेखाया आयुष्यरेखाया च अन्तरे करभाभिमुखं गच्छति। मातृरेखा यदा पुष्टा स्यात् तदा मनुष्यः शास्त्रज्ञः वक्ता स्थिरमती च भवति। यदा इयं रेखा श्रृङ्खलायुक्ता स्यात् तदा मनुष्यः चञ्चलः भवति। यदा अतिदीर्घा सूक्ष्मा च स्यात् तदा नरः धूर्तः भवति। यदा सूक्ष्मरेखाभिः भेदयुक्ताः स्यात् इयं रेखा तदा मानसिक रोगः भवति। यदा मस्तिष्करेखोपरि यवस्य चिह्नं स्यात् तदा शुभकारकः भवति इति ज्ञातव्यम्। इतः परं भाग्यरेखायाः विचारः करिष्ये। इयं रेखा प्रायशः मणिबन्धस्य ऊर्ध्वभागतः करतलस्य मध्यभागतः वा ग्रहाणां पर्वताभिमुखं गच्छति। भाग्यरेखा यदा शनिपर्वतान्तं यावत् गच्छेत् तदा मनुष्यः सौभाग्यशाली भवति। उक्तमपि विलसति मणिबन्धान् मन्दगा यत्र भाग्या भवति स हि मनुष्यो अत्यन्त सौभाग्यशाली। इयं रेखा यदा बुद्धपर्वन्तं यावत् गच्छति तदा मनुष्यः शास्त्रज्ञः भवति। यदा इयं रेखा गुरुपर्वतं यावत् गच्छति तदा मनुष्यः कर्मनिष्ठः महत्वाकांक्षी च भवति। यस्य हस्ते भाग्यरेखा न स्यात् तदा सः उद्योगरहितः भवति इति ज्ञातव्यम्। यदि भाग्यरेखा भग्ना स्यात् तदा सः सदैव कष्टम् अनुभवति। उक्तं च भवति यदि स भग्ना केवलं यस्य हस्ते अनुभवति तदा सौ लौकिकं कष्टजालम्। भाग्यरेखा यावत् प्रमाणकेषु वर्षेषु भग्ना स्यात् तावत् प्रमाणकेषु वर्षेषु मानव जीवने कष्टमायाति इति ज्ञातव्यम्। यदि भाग्यरेखा सरला शुद्धा च स्यात् तदा मनुष्यस्य संपूर्ण कष्टस्य विनाशम् भवति। यदि सरला विशुद्धा शोभते भाग्यरेखा अखिल मनुज कष्टं याति सद्यो विनाशम् इति आचार्येण उक्तं वर्तते। इतः परं विवाहरेखायाः विचारः करिष्यते। गर्भे आयुष्यरेखायाः उपरि कनिष्ठायाः च अधः वर्तमानरेखा विवाहरेखा इति उच्यते। इयं रेखा यदा शुभलक्षणयुक्ता स्यात् तदा दाम्पत्यसुखस्य प्राप्तिः भवति। यदि विवाहरेखायाः शाखा हृदयरेखाभिमुखं गच्छेत् तर्हि विवाहविच्छेदः भवति इति ज्ञातव्यम्। यदा इयं रेखा ऊर्ध्वभागे अङ्गुल्याभिमुखं गच्छेत् तदा मनुष्यस्य विवाहः न भवेत् इति ज्ञातव्यम्। इतः परं सन्तानरेखायाः विचारः करिष्यते। अंगुष्ठस्य मूले स्थिताः तिर्यकरेखाः सन्ततिरेखाः भवन्ति। तासु या दीर्घाः स्थूलाः च रेखाः भवन्ति ताः पुत्रप्राप्तेः द्योतकाः भवन्ति। या च ह्रस्वाः सूक्ष्माः च रेखाः भवन्ति ताः
कन्या प्राप्ते द्योतिकाः भवन्ति। एतासु रेखासु छिन्ना स्पष्टाः अस्पष्टाः च रेखाः सन्ततीनां मृत्युद्योतिकाः भवन्ति। स्पष्टा शुद्धा च रेखाः सन्तानसुखं प्रददति। इतः परं नरस्य अंगे चिन्ह विचारः करिष्यते। यतो हि हस्ते यदा रेखोपरि पर्वतोपरि वा चिह्नं स्यात् तदा स्वकीय स्वतंत्र फलं ददाति चिह्नं। हस्ते यदा मत्स्यः शंखः छत्रः दण्डः अंकुशं ध्वजः एतानि चिह्नानि स्युः तदा धनवान् भवति मनुष्यः। यदा खड्गस्य चिह्नं स्यात् तदा शूरवीरः भवति इति ज्ञातव्यम्। यदा हस्ते वृषभस्य चिह्नं स्यात् तदा वैश्यकार्ये प्रवृत्तः भवति मनुष्यः। यदा हस्ते वृक्षस्य मन्दिरस्य च चिह्नं दृश्यते तदा मनुष्यः तपस्वी भवति। यदा हलस्य चिह्नं स्यात् तदा कृषकः भवति इति ज्ञातव्यम्। परञ्च एतद् विपर्ये सति यदा कुम्भस्य चिह्नं स्यात् तदा अरिष्टकरः भवति। एतानि चिह्नानि यदा स्त्रियाः अङ्गेषु भवेयुः तदा शुभकारकं भवति। उक्तं च अंकुशं कुण्डलं चक्रं यस्या पाणितले भवेत् पुत्रं प्रसूयते नारी नरेन्द्रं लभते पति। पादस्य तले एव चिह्नस्य विचारः भवति। यदा चरणस्य तले नाम पादस्य तले यदा चक्रस्य चिह्नं स्यात् तदा मनुष्यः चक्रवर्ती राजा भवेत् इति ज्ञातव्यम्। यदा यवस्य चिह्नं स्यात् तदा मनुष्यः भाग्यशाली भवेत्। वस्तुतः सामुद्रिक शास्त्रे रेखाभिः प्राप्तफलैः सह स्त्रीणां पुरुषाणां च अंगानां शुभाशुभस्य लक्षणवशात् जीवने सुखस्य दुःखस्य च विचारः वर्णनमस्ति। अंगविचारक्रमे आदौ पुरुषस्य अंगविचारः क्रियते। यदा नरस्य ललाटम् उन्नतः स्यात् तदा शुभकारकः भवति। यदा नरस्य केशः अधिकः स्यात् तदा राजा भवेत्। इतः परं नेत्रस्य विचारः क्रियते। असिते नेत्रे सति धनवान् भवेत् इति ज्ञातव्यम्। पिङ्गल नेत्रम् अशुभं भवति इति निश्चितरूपेण ज्ञातम्। नरस्य नासिकायाः विचारः क्रियते। यदा सुखसदृशः नरस्य नासिका स्यात् तदा मनुष्यः राजा भवेत्।
समांसौ सृष्टौ बाहु शुभकारकौ भवेताम् इति ज्ञातम्। पादौ कुर्मोन्नतौ शुभदायकौ भवेताम्। इतः परं कन्यायाः अङ्गलक्षणस्य विचारः कुर्मः। कन्यायाः केशः यदा स्निग्धा कृष्णवर्णात् स्यात् तदा शुभकारकः भवति। ललाटं यस्याः स्त्रियः रोमभिः नाडीभिः रहितम् उच्चं च भवति सा शुभलक्षणा भवति। इतः परं स्त्रियाः नेत्रस्य विचारः क्रियते। यस्याः नेत्रे नीलकमलसदृशे नासिका समीपवर्ती च भवतः सा शुभलक्षणा भवति। इतः परं कन्यायाः नासिकायाः विचारः। मध्यकारा नासिका शुभा भवति इति ज्ञातम्। यस्याः ओष्ठं मुखं शुष्कं भवति सा कन्या कलहयुक्ता भवति इति ज्ञातम्। यस्याः स्त्रियः पादस्य तर्जनी अंगुष्ठात् दीर्घो भवति सा पतिगृहं त्यजति एवं ज्ञातव्यम्। एतेन सह मनुष्यस्य अंगे तिलस्य फलस्य एव विचारः भवति। वस्तुतः तिलः मानव शरीरे यदा स्यात् तदा स्वकीय स्वतंत्र फलं ददाति। यतोहि तिलस्य फलस्य ज्ञानम् आवश्यकं भवति। यदा अंगुल्यासु तर्जनी अंगुल्याः पार्श्वे यदा तिलः स्यात् तदा मनुष्यः द्वेषी दुष्टः च भवति। मध्यमायाः पार्श्वे यदा स्यात् तिलः तदा शान्तः सुखी च भवति। यदा अनामिकायाः पार्श्वे भवति तदा विद्यया धनेन च युक्तः भवति मनुष्यः। कनिष्ठायाः यदा पार्श्वे तिलः भवति तदा धनी पुत्रसुखयुक्तः भवति। अंगुष्ठस्य पार्श्वे यदा तिलः स्यात् तदा मनुष्यः यात्री भवति। नाम यात्रायामेव तस्य समयः व्यतीतः भवति। करतले यदा नाम करतलस्य मध्ये यदा तिलः स्यात् तदा निरन्तरं धनागमनं भवति। यदा ललाटे तिलः स्यात् तदा ललाटिको भवति इति ज्ञातव्यम्। अर्थात् कार्येषु असमर्थः भूत्वा स्वामिनां मुखाभिमुखं पश्यति अर्थात् पराश्रयी भवति। नेत्रे यदा तिलः स्यात् तदा मनुष्यः परिस्त्रीगामी भवति किञ्च आकर्षणयुक्तः भवति। कर्णे यदा तिलः स्यात् तदा सर्वार्थसिद्धियुक्तः मनुष्यः भवति। नासिकायां यदा स्यात् तदा दुष्टः अभिमानी च भवति। कपोले यदा तिलः स्यात् तदा सौन्दर्ययुक्तः भवति। अधरोष्टे यदा तिलः स्यात् तदा नरः अत्यन्त लोभी भवति। यस्य कंठे तिलः स्यात् स भक्तिकार्ये प्रवृत्तः भवति। यस्य हृदये तिलः स्यात् सः मनुष्यः सौभाग्ययुक्तः भवति। उत्तम च कपोले सुषुमायुक्तः लोभी स्यात् अधरे तिलः कंठे भक्तः मनुष्यो स्यात् हृदि सौभाग्यकारकः।
यदा लिंगे कीलः स्यात् तदा स्त्रियासु आसक्तः भवति मनुष्यः। यदा जङ्घयोर्भवति तदा रसिकः भवति। पादे यदा यदा चरणस्य तले नाम पादस्य तले यदा कीलः स्यात् तदा नृपस्य वाहनयुक्तः भवति अर्थात् सेवकः भवति। वस्तुतः पुरुषस्य दक्षिणाङ्गे कन्यायाः वामाङ्गे कीलः शुभकारकः भवति। एतैः विषयैः साकं मानवजीवने अन्यविषयाणामपि ज्ञानं कर्तुं शक्यते। यथा नष्टवस्तुज्ञानं गर्भे पुत्रकन्यादिविचारः इत्यादिकानां विषयाणां ज्ञानं सम्यक्तया कर्तुं शक्यते। एतेषां विषयाणां ज्ञानाय सर्वप्रथमं हस्ते नक्षत्रचक्रस्य स्थापनं कर्तव्यम्। नष्टवस्तूनां ज्ञानस्य विचारक्रमे यस्मिन् नक्षत्रे वस्तुः नष्टं स्यात् तत् नक्षत्रं करतलमध्ये स्थापयित्वा नक्षत्रक्रमानुसारेण नक्षत्रचक्रस्य निर्माणं करणीयम्। प्रश्नक्रमे नरः दैवज्ञस्य यस्याः अङ्गुल्याः स्पर्शं करोति तस्याः स्थितिवशात् नष्टवस्तुनः प्राप्तिः प्राप्तिर्वा लाभालाभस्य वा तस्करस्य वर्णादीनां ज्ञानं भवितुमर्हति। वस्तुतः प्राप्ति अप्राप्तिर्वा विचारक्रमे यदि वस्तुनः नाम्ना नक्षत्रं हस्तस्य दक्षिणभागे पश्चिमभागे एवं च अङ्गुलीनाम् अग्रभागेषु स्थितः स्यात् तदा नष्टवस्तुनः प्राप्तिः न भवेत् इति ज्ञातव्यम्। यदि च पूर्वदिशि अंगुष्ठस्य द्वितीये तृतीये वा पर्वे स्थितः स्यात् तदा नष्टवस्तुनः प्राप्तिः भवति इति ज्ञातव्यम्। यदा उत्तरदिशि स्थितः स्यात् तदा विलम्बेन वस्तुनः प्राप्तिः भवेत्। यदि करतलस्य मध्ये एव स्यात् तर्हि वस्तुनः स्थितिः पृच्छकस्य गृहे वा पार्श्वे एव अस्ति, केवलं नष्टस्य भ्रमः एव अस्ति इति ज्ञातव्यम्। अङ्गुलीनां वर्णानां ज्ञानं कृत्वा तस्करस्य वर्णस्य ज्ञानं कर्तुं शक्यते। यदा पृच्छकः दैवज्ञस्य कनिष्ठा अङ्गुल्याः स्पर्शं करोति तदा तस्करः ब्राह्मणवर्णस्य अस्ति। यदा अनामिका अङ्गुल्याः स्पर्शं करोति तदा तस्करः क्षत्रियवर्णस्य अस्ति। यदा मध्यमा अङ्गुल्याः स्पर्शं करोति तदा वैश्यवर्णस्य अस्ति। यदा तर्जनी अङ्गुल्याः स्पर्शं करोति पृच्छकः तदा तस्करस्य वर्णः शूद्रः अस्ति। यदा अंगुष्ठस्य स्पर्शं करोति तदा तस्करः वर्णसंकरः अस्ति इति ज्ञातव्यम्। तस्करस्य आयुषः अपि ज्ञानं कर्तुं शक्यते अङ्गुलीवशात्। यदा कनिष्ठा अङ्गुल्याः स्पर्शं करोति तदा तस्करः बाल्यः अस्ति इति ज्ञातव्यम्। यदा अनामिका अङ्गुल्याः स्पर्शं करोति तदा तस्करः कुमार अवस्थायाम् अस्ति इति ज्ञातव्यम्। यदा मध्यमाङ्गुल्याः स्पर्शं करोति तदा युवावस्थायां
तस्करः भवेत्। यदा तर्जनी अङ्गुल्याः स्पर्शं करोति तदा प्रौढावस्थायां तस्करः अस्ति इति ज्ञातव्यम्। यदा गुष्ठस्य स्पर्शं करोति तदा तस्करः वृद्धावस्थायाम् अस्ति इति ज्ञातव्यम्। इतः परं रमणशास्त्रस्य स्वरूपस्य चर्चा अस्माभिः करिष्यते। वस्तुतः संस्कृते क्रीडनकम् इत्यस्मिन् अर्थे रमणकम् इति शब्दः विद्यते। अद्यापि गुर्जरभाषायां क्रीडनकानि इत्यस्मिन् अर्थे रमकड़ा एषः शब्दः प्रयुज्यते। प्राकृतभाषासु एषः शब्दः रमण इत्येवम् उच्चार्यते स्म। कालान्तरेण एतस्य उच्चारणं रमनोड् इत्येवम् अभवत्। यस्य च उच्चारणम् अरबी भाषायां रमन इति जातम्। इत्थम् एतस्य शास्त्रस्य नाम रमलक शास्त्रम् इति जातम्। पाचकाः द्यूतादिक्रीडायाम् उपयुक्तानि एव क्रीडनकानि अथवा रमणकानि एव। अस्मिन् शास्त्रे येषाम् एव उपयोगः भवति, अत एव एतत् रमलक शास्त्रमिति नाम्ना प्रसिद्धम्। रमते इति रमः पश्चाद्यच् लाट् इति लः ज्ञवत् रमस्य लः रमलः इति कैचित् आचार्यैः कथितं वर्तते। वस्तुतः प्राक्काले समुदितं यवनेषु विकसितमिदं यावन् परिचायकरूपेण रमणशब्देन रमणशास्त्रेण मनुष्यस्य जीवनस्य प्रत्येकस्य विषयस्य विचारः सम्यक्तया कर्तुं शक्यते। रमणशास्त्रे अष्टपाशकाः प्रयुक्ताः भवन्ति। एते पाशकाः अष्टधातुना निर्मिताः भवन्ति। प्रत्येकं पाशके षड्मुखानि भवन्ति। तेषु द्वे कीलते भवतः। अवशिष्टेषु चतुर्षु मुखेषु ऊर्ध्वभागे चत्वारः बिन्दवः भवन्ति, अधोभागे च द्वौ बिन्दु भवतः। द्वयोः पार्श्वस्थयोः वर्तमानयोः मुखयोः प्रत्येकं त्रयः बिन्दवः भवन्ति। तयोः आकारः तु भिन्नः भवति। एकेन बिन्दुना युक्तं मुखम् एतेषु न भवति इति विशेषः। पाशकैः शुभाशुभस्य ज्ञानार्थं षोडशशकलानां रचना क्रियते। अत्र पाशकेषु आगच्छन्तीनां संख्यानां समूहः एव शकलानि इति उच्यते। शकलानाम् आकृति निर्धारणक्रमे पाशकेषु यदा एकः बिन्दुः स्यात् तदा तत्र शून्यं ज्ञेयम्। यदा च समान्तरे द्वौ बिन्दुः स्तः तदा रेखा ज्ञेया इति विषयोपरि ध्यानं दातव्यम्। पाशकैः षोडशशकलानां निर्माणं भवति। षोडशशकलेषु लह्यानं, कब्जुल दाखिलम, कब्जुल खारिजम, जमातम, फरहा, उकला, अंकिशः, उमरा, बयाजम, नुसतुल खारिजम, नुसतुल दाखिलम, अवते खारिजम, नकी, अवते दाखिलम, इज्जतमा, तरीखम। एतस्य स्वरूपं सम्यक्तया
आकृतिमाध्यमेन ज्ञातुं शक्यते। सकलानां निर्माणं यदा पाषाणान् प्रस्तरोपरि प्रक्षिप्यन्ते तदा भवति, एवं मया पूर्वमेव उक्तम्। तदा सकलानाम् आधारेण फलादेशस्य कथं क्रियते इत्यस्य विचारक्रमे प्रस्तरः कः अस्ति इति विषयस्य ज्ञानम् आवश्यकम्। यस्य उपरि पाषकाणि क्षिप्यन्ते सः प्रस्तरः इति उच्यते। प्रस्तरे षोडश भावाः भवन्ति। प्रश्नकर्ता एकदा एतानि पाषकाणि प्रस्तरे क्षिपति, तदनन्तरं दैवज्ञः चिह्नानाम् अभिज्ञानं करोति। पाषकेषु आगतानां चिह्नानां दिक्, भावः इत्यादीनाम् आधारेण फलादेशः क्रियते। कश्चन यदि अपहरणात्, राजबन्धनात् वा कदा मुक्ति भविष्यति इति पृष्ट्वा प्रस्तरे पाषकाणि क्षिपति, एवं च यदि द्वादश भावे खारिज शकलेषु किंचन शकलम आयाति तर्हि बंधनात् अचिरात् मुक्ति भविष्यति इति ज्ञातव्यम्। आकृतेषु खारिज शकलम कथं भवति इति सम्यक्तया ज्ञानं कर्तुं शक्यते। द्वादश भावे दाखिल शकलेषु किंचन शकलम आयाति तर्हि बंधनात् मुक्ति न भविष्यति इति ज्ञातव्यम्। इत्यादिना संक्षेपेण हस्तरेखा रमलशास्त्रयोः स्वरूपम् अस्माभिः ज्ञातम्। धन्यवादः।